ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणताय क्लेशनाशाय गोविन्दाय नमो नमः। अथ षष्ठोऽध्यायः। श्रीशुक उवाच अथ ब्रह्मात्मजैर्देवैः प्रजेशैरावृतोऽभ्यगात् भवश्च भूतभव्येषु ययौ भूतगणैर्वृतः इन्द्रो मरुद्भिर्भगवानादित्या वसवोऽश्विनौ ऋभवोऽङ्गिरसो रुद्रा विश्वे साध्याश्च देवता गन्धर्वाप्सरसो नागाः सिद्धचारणगुह्यकाः ऋषयः पितरश्चैव सविद्याधर किन्नराः द्वारकामुपसञ्जगमुः सर्वे कृष्णदिदृक्षवः वपुषा येन भगवान् नरलोकमनोरमः यशोवितेन लोकेषु सर्वलोकमलापः तस्या विराजमानायां समृद्धायां महर्षिभिः यचक्षता वितृप्ताक्षा कृष्णमदभुतदर्शना स्वर्गोद्यानोपगतैर्माल्यैश्चादयन्तो यदुत्तमा गीर्भिश्चित्रपदार्थाभिस्तुष्टुर्जगदीश्वर देवा ऊचुः नतास्मते नाथ पदारविन्दां बुद्धेन्द्रियप्राणमनो वचोभिः यचिन्त्यतीन्तर्हृदि भावयुक्तैर्मुमुक्षुभिः कर्ममयोरुपासात् त्वं मायया त्रिगुणयात्मनि दुर्विभाव्यं व्यक्तं सृजस्य वसिलों वसि तद्गुणस्थः नैतेर्भवान् जितकर्मभिरज्यते वै यस्वे सुखे व्यवहितेभिरतो न वद्यः शुद्धिर्नृणां न तु तथेड्यदुराशयानां विद्याश्रुताध्ययनदानतपक्रियाभिः सत्त्वात्मनां वृषभते यशसि प्रवृद्धा सच्छ्रद्धया श्रवणसामृतया यथा स्यात् स्यान्नस्तवाङ्घ्रिरशुभाय शयधूमकेतो क्षेमाय यो मुनिभिरादरदो यौमानः स्यान्नस्तवाङ्घ्रिरशुभाशय धूमकेतो क्षेमाय यो मुनिभिरादरिदो ह्यमानः
यः सात्वतैः समविभूतय आत्मवद्भिर्व्यूहेर्चिता सवनसा स्वरते क्रमाय यश्चिन्त्यते प्रयत्तपाणिभिराध्वराग्नौ त्रय्या निरुक्तविधि नेसहविर्गृहीत्वा अध्यात्मयोग उत योगिभिरात्ममायां जिज्ञासुभिः परमभागवते परिष्टः पर्युष्टया तव विभो वनमालयेयां संस्पर्धिनीं भगवती प्रतिपत्निवच्छ्री यः स्वप्रणीतममु यार्हणमाददन्न भूया सदाङ्घ्रिरसुभाषय धूमकेतुः केतुस्त्रिविक्रमयुता त्रिपतत्पताको यस्ते भयाभयकरो सुरदेवचंवो स्वर्गाय साधुसुखले स्वितराय भूमल्पादा पुनातु भगवन् भजतामघं नः नश्योत गाव इव यस्य वशे भवन्ति ब्रह्मादयस्तनुभृतो मिथुरर्ध्यमाना कालस्य ते प्रकृतिपूरुषयो परस्याशं नस्तनोतु चरणा पुरुषोत्तमस्य अस्यासि हेतुरुदयसिति संयमानामव्यक्तजीवमहतामपि कालमाहुः सोऽयं तृणाविरगिलापचये प्रवृत्ता कालो गभीररय उत्तमपुरुषस्त्वा त्वत्तः पुमांसमधिगम्य यया स्ववीर्यां धत्ते महान्तमिव गर्भममोघवीर्यः सोऽयं दयानुगतयात्मनयाण्डकोशमहैमम ससर्ज बहिरावरणैरुपेत ततस्थुषश्च जगता च भवानधीशो यन्माययोऽथ गुणविक्रिययोपनीतान् अर्थाञ्जुषन्नपि ऋषिगपतेन लिप्तो येन्द्ये स्वतः परिहृतादपि विव्यति स्म स्यास्मायावलोकलवदर्शितभावहारी भ्रूमण्डलप्रहितसौरतमन्त्रसौण्डे
पत्न्यस्तु षोडशसहस्रमनङ्गबाणैर्यस्येन्द्रियं विमथितुं करणैर्न विव्याः बिभ्यस्तवामृतकथोदवः स्त्रीलोक्या पादो वनेज सरिता समलानि हन्तो आनुस्रवं श्रुतिभिरङ्घ्रि जमङ्गसङ्गैस्तीर्थद्वयं शुचिषदस्त उपस्पृशन्ति बादरायणीरुवाच इत्यभिष्टूय विबुधैः शेषः सतधितिर्हरेः अभ्यभासत गोविन्दं प्रणम्याम्बरमाश्रितः ब्रह्मोवाच भूमेर्भारावताराय पुरा विज्ञापितः प्रभो तमसमाभिरशेषादमंस्तथैवोपपादिता धर्मश्च स्थापिता सत्सु सत्यसन्धेषु वै त्वया कीर्तिश्च दीक्षु विक्षिप्ता सर्वलोकमलापः अवतीर्या यदुर्वंशे बिभ्रतरूपमनुत्तमा कर्माण्युद्दामवृत्तानि हिताय जगतो कृता यानि ते चरितानि सा मनुष्या साधवः कलौ तरिस् शृण्वन्तः कीर्तयन्तश्च तरिष्यन्त्यञ्जसा तमः यदुवंशीवतीर्णस्य भवतः पुरुषोत्तमा सरच्छतं व्यतीयाय पञ्चविंशाधिकं प्रभो नाधुना ते खिलाधार देवकार्यावशेषिता कुलं च विप्रशापेन नष्टप्रायमभूदिदा ततस्वधाम परमं विशस्व यदि मन्यसे स लोकपालान् लोकपालान्नापाहि वैकुण्ठ किङ्करान् श्रीभगवानुवाच अवधारितमेतन्मे यदार्थ विविधेश्वरा कृतमन्वः कार्यमखिलं भूमिर्भारोऽवतारितः तदिदं यादवकुलं वीर्यशौर्यासुयोद्धता लोकं जिगीक्षदरुद्धं मे वेलयेव महार्णवः यद्य संहृत्य दृप्तानां यदूनां विपुलं कुलाम् गन्तास्म्यनेन लोकोऽयमुद्वेलेन विनक्ष्यति इदानीं नाथ आरब्ध कुलस्य द्विजशापतः यास्यामि भवनं ब्रह्मन्नेतदन्ते तव नघ श्रीशुकोवाच इत्युक्तो लोकनाथेन स्वयंभो प्रणिपत्यता सह देवगणैर्देवा स्वधाम समपद्यता तस्या महोदपातान् द्वारवत्यां समुत्थिता विलोक्य भगवानाः यदुवृद्धान् समागता श्री
श्रीभगवानुवाच इति वै सोमहोतपाता व्युत्तिष्ठन्ति सर्वतः सापश्चानः कुलस्यासि ब्राह्मणेभ्यो दुरत्ययः नावस्तव्यामिहासमाभिर्जिजीविषुभिरार्यकाः प्रभासं सुमहत्पुण्यं यास्यामुद्यैव माचिरा यत्र स्नात्वा दक्षशापात् गृहीतो यक्ष्मणो डुराट् विमुक्ता किल्बिषा सद्यो भेजे भूया कलोदया वयं ततस्मिन्ना प्लुत्या तर्पयित्वा पितॄन्सुरान् भोजयित्वोऽसिजो विप्रान्नाना गुणवतान्धसा तेषु दानानि पात्रेषु श्रद्धयोक्त्वा महान्ति वै वृजिनानि तरिष्यामो दानैर्नोभिरिवार्णवा श्रीशुक उवाच एवं भगवतादिष्टा यादवाकुलनन्दना गन्तुं कृतधियस्तीर्थं स्यन्दनान् समयुयुजान् तन्निरीक्ष्योद्धवो राजन् श्रुत्वा भगवतोदिता दृढवारिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विविक्तोपसंगम्य जगतामीश्वरेश्वरा प्रणम्य शिरसा पादौ प्राञ्जलिस्तमभाषत उद्धव उवाच देवदेवेश योगेश पुण्यश्रवणकीर्तना संहृत्यैतत्कुलं नूनं लोकं सन्त्यक्षते भवान् विप्रशापं समर्थोऽपि प्रत्यहन्ना यदीश्वरः नाहं तवाङ्घ्रिकमलं क्षणार्धमपि केशव त्यक्तुं समुत्सहेनाथ स्वधाम नय मामपि तव विक्रीडितं कृष्णार्णां परममङ्गला कर्णपीयो समास्वाद्य त्यजत्यन्यस्पृहां जनः शय्यासनाटनस्थानस्नानक्रीडासनादिषु कथं त्वां प्रियमात्मानं वयं भक्ता त्यजेमहि त्वयोपयुक्तस्रग्गन्धा वासोऽलङ्कारचर्चिता उच्छिष्टभोजिनो दासास्तव मायां जयेमहि वातरसनाय ऋषयाश्रमणा ऊर्ध्वमन्थिनः ब्रह्माख्यं धाम ते यान्ति शान्ता सन्न्यासिनो मलाः वयं द्वे महायोगिन ब्रह्मन्दा कर्मवर्तमसु त्वद्वार्तया तरिष्यामस्तावकैर्दुस्तरं तमः स्मरन्ता कीर्तयन्तस्ते कृतानि गदितानि च प्रत्युस्मिते क्षणक्ष्वीलेयन्नृलोकविडम्बना श्रीशुक उवाच एवं विज्ञापितो राजन् भगवान् देवकीसुतः एकान्तिनं प्रियं वृत्यामुद्धवं समभाषत स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे षष्ठोऽध्यायः।
कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। बोलिए भागवत भगवान की जय।